षष्ठोऽध्यायः प्रथमः पादः एकाचोद्वे प्रथमस्य अजादेर्द्वितीयस्य नन्द्राः संयोगादयः पूर्वोऽभ्यासः उभे अभ्यस्तं जक्षित्यादयः षट् तुजादीनां दीर्घोऽभ्यासस्य लिटिधातोरनभ्यासस्य संयङ्गोः श्लौ चङ्गे दाश्वान् मीढ्वांश्च शङ्गः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे बन्धुनि बहुव्रीहौ वचिस्वपि यजादीनाङ्किते ग्रहिज्या वयिव्यधिवष्टि विचति वृश्चति पृच्छति भृज्यतीनाङ्गिति च लिट्यभ्यासस्योभयेषां स्वापेश्चङ्गे स्वपिस्यमिव्येयायङ्गे न वशः चायः के स्फायस्फे निष्ठायां स्त्यः प्रपूर्वस्य द्रवमूर्तिस्पर्शयोष्यः प्रतिश्च विभाषाभ्यवपूर्वस्य श्रुतं पाके प्यायः पे लिट्यङ्गोश्च विभाषाश्वेः णौ च संश्चङ्गोः वः सम्प्रसारणमभ्यस्तस्य च बहुलं छन्दसि चायः के अपस्पृदेथा मानृचुरानृहुश्चिच्युषेदित्याजश्राताः श्रुतमाशीराशीर्ताः न सम्प्रसारणे सम्प्रसारणं लिटिवयो यः पश्चास्यान्यतरस्याङ्किते वेञः ल्यपि च ज्यश्च व्यश्च विभाषापरेः आदेच उपदेशेषिते नव्यो लिटि स्फुरति स्फुलत्योर्घञि क्रीं जी नाम्नौ सिद्ध्यतेरपारलौकिके मीनाति मिनोति दीङ्गान्यपि च विभाषा लीयतेः हिदेश्छन्दसि अपगुरोणमूले चिस्फुरोर्णौ प्रजने वीयतेः विभेतेर्हेतुभये नित्यं स्मयतेः सृजिदृशोर्झल्यमकिते अनुदात्तस्य चर्तुपथस्यान्यतरस्यां शीर्षच्छन्दसि ये च तद्धिते पद्दन्नो मासृन्निशशन् यूषन् दोषन्यकैछकन्नुदन्नासैच्छस्प्रभृतिषु धात्वादेशसहसः णोनः लोपोव्योर्वले वेरपृक्तस्य हल्ज्ञाभ्यो दीर्घात् स्तुतिस्य पृक्तं हल् एङ्ग्रस्वात् सम्बुद्धेः शिश्छन्दसि बहुलं ह्रस्वस्य प्रतिकृतितुक् संहितायां छे च आङ्माङ्गोश्च दीर्घात् पदान्ताद्वा इको यणचे एचोय वा यावः वान्तोयि प्रत्यये धातोस्तन्निमित्तस्यैव शय्यजय्यौ शक्यार्थे क्रय्यस्तदर्थे भय्यप्रवय्ये च छन्दसि एकः पूर्वपरयोः अन्तादिवच्च शत्वतुकोरसिद्धः आद्गुणः वृद्धिरेचे इत्येधत्युट्सु आटश्च उपसर्गाद्रिति धातौ वासुप्यापिशलेः औतंशसोः एङ्गिपररूपम् ओमाङ्गोश्च उस्य पदान्तात् अतो गुणे अव्यक्तानुकरणस्यात इतौ नाम्रेडितस्यान्तस्य तु वा अकस्सवर्णे दीर्घः प्रथमयोः पूर्वसवर्णः तस्माच्छसो नः पुंसि नादिचि दीर्घाज्जसि च वाच्छन्दसि अमिपूर्वः सम्प्रसारणाच्च एङ्गः पदान्तादति नसिगसोश्च ऋत उद् अतो रोरप्लुतादप्लुते हषि च प्रकृत्यान्तः पादम् अव्यादवद्यादवक्रमुरव्रताय ममन्तवस्युषु च यजुष्युरः आपोजुषाणो वृष्णो वर्षिष्ठे अम्बे अम्बाले अम्बिके पूर्वे अङ्ग इत्यादौ च अनुदात्ते च कुधपरे अवपथासि च सर्वत्र विभाषागोः अवङ्स्फोटाय नस्य इन्द्रे च प्लुतप्रगृह्याचि नित्यम् आङ्गोनुनासिकश्छन्दसि बहुलम् इको सवर्णे शाकल्यस्य ह्रस्वश्च ऋत्यकः अप्लुतवदुपस्थिते ई चाक्रवर्मणस्य दिव उत् एतत्तदोः सुलोपो गोरणै समासे हले स्यश्छन्दसि बहुलम् शोचिलोपे चेत्पादपूरणं सुट्कात् पूर्वः सम्परिभ्यां करोतौ भूषणे समवाये च उपात्प्रतियत्नवैकृतवाक्याध्याहारेषु किरतौ लवने हिंसायां प्रतिश्च अपाच्चतुष्पाच्छकुनिष्वालेखने कुस्तुम्बुरूणि जातिः अपरस्पराः क्रिया सातत्ये गोष्पदं सेविता सेवितप्रमाणेषु आस्पदं प्रतिष्ठायाम् आश्चर्यमनित्ये वर्चस्के वस्करः अपस्करोऽर्थाङ्गं विष्किरः शकुनौ वा ह्रस्वाच्चन्द्रोत्तरपदे मन्त्रे प्रतिष्कषश्च कषेः प्रस्कण्व हरिश्चन्द्रावृषि मस्करमस्करिणौ वेणुपरिव्राजकयोः कास्तीराजस्तुन्दे नगरे पारस्कर प्रभृतीनि च संज्ञायाम् अनुदात्तं पदमेकवर्जं कर्षात्वतो घयोन्त उदात्तः मीच्छादीनां च अनुदात्तस्य च यत्रोदात्तलोपः धातोः चितः तद्धितस्य कितः तिसृभ्यो जसः चतुरश्शसि सावेका च तृतीयादिर्विभक्तिः अन्तोदात्तादुत्तरपदादन्यतरस्यामनित्यसमासे ऐञ्चेश्छन्दस्य सर्वनामस्थानम् ऊडिदम्पदाद्यप्पु म्रैद्युभ्यः अष्टनो दीर्घात् शतुरनुमो नद्यजादि उदात्तयणो हल्पूर्वात् नोङ् धात्वोः ह्रस्वनुड्भ्यां मतो नाम
तामन्यतरस्यां याश्छन्दसि बहुलं षट्त्रिचतुर्भ्यो हलादिः जल्युपोत्तमं विभाषा भाषायां न गोष्वंसाववर्णराडङ्कृभ्यः दिवोज्जल ऋचान्यतरस्यां तित्स्वरितं तास्यनुदात्तेङ्गितुपदेशाल्ल सार्वधातुकमनुदात्तमन्भिवङ्गोः आदिस्य चोन्यतरस्यां स्वपादिहिंसामच्चनिटि अभ्यस्तानामादिः अनुदात्ते च सर्वस्य सुबि भी ह्री भृहुमदजनधन दरिद्रा जागरां प्रत्ययात् पूर्वं पिति लिति आदिर्नमुल्यन्यतरस्याम् अचः कर्तृयके थलि च सेटीदन्तो वा नित्यादिर्नित्यम् आमन्त्रितस्य च पथिमथोः सर्वनामस्थाने अन्तश्च तवैयुगपत् क्षयो निवासे जयः करणं वृषादीनां च संज्ञायामुपमानं निष्ठा च द्वयजनात् शुष्कधृष्टौ आशितः कर्ता रिक्ते विभाषा जुष्टार्पिते च छन्दसि नित्यं मन्त्रे युष्मदस्मदोर्ग्नसि ङयि च यतो नावः ईडवन्दवृशंसदुहान्यतः विभाषा वेण्विन्धानयोः त्यागरागहासकुहश्वठकृतानाम् उपोत्तमं वृति संज्ञन्यतरस्यां मतोः पूर्वमात् संज्ञायां स्त्रियाम् अन्तोवत्याः ईवत्याः चौ समासस्य द्वितीयः पादः बहुव्रीहो प्रकृत्या पूर्वपदं तत्पुरुषे तुल्यार्थतृतीया सप्तम्युपमाना व्ययद्वितीया कृत्याः वर्णो वर्णेष्वनेते गाधलवणयोः प्रमाणे दायाद्यन्दायादे प्रतिबन्धिचिरकृच्छ्रयोः पदे पदेशे निवाते वातत्राणे शारदेनार्तवे अध्वर्युकषाययोर्जातौ सदृशप्रतिरूपयोः सादृश्ये दिगो प्रमाणे गन्तव्यपण्यं वाणिजे मात्रोपज्ञोपक्रमच्छाये नपुंसके सुखप्रिययोर्हिते प्रीतौ च स्वं स्वामिनि पत्या वैश्वर्ये न भूवाक्चिद्दिधिषु वा भुवनम् आशङ्काबाधनेदीयस्सु सम्भावने पूर्वे भूतपूर्वे सविधसनिडसमर्याद सवेश सदेशेषु सामीप्ये विस्पष्टादीनि गुणवचनेषु श्रज्यावमकन्पापवत्सु भावे कर्मधारये कुमारश्च आदिः प्रत्ययेनसि ऊगेष्वन्यतरस्यां दिगन्तकालकपालभगालशरावेषु द्विगौ बह्वन्यतरस्यां दृष्टिवितस्त्योश्च सप्तमी सिद्धशुष्कपक्वबन्धेष्वकालात् परिप्रत्युपापावर्ज्यमानाहो रात्रावयवेषु राजन्यबहुवचनद्वन्द्वेन्धकवृष्णिषु संख्या आचार्योपसर्जनश्चान्ते वासी कार्तकौजपादयश्च महान् व्रीह्य प्राह्णगृष्टिश्वासजाबाल भारभारतहैलहीलरोरव प्रवृद्धेषु क्षुल्लकश्च वैश्वदेवे उष्ट्रस्सादिवाम्योः कौः साधसादिसारथिषु गुरुगार्हपतरिक्त गुर्वसूतजरत्यश्लील दृढरूपा पारे वडवा तैतिलकद्रुः पण्यकम्बलो दासी भाराणाञ्च चतुर्थी तदर्थे अर्थे ते च कर्मधारये निष्ठा अहीने द्वितीया तृतीया कर्मणि गतिरनन्तरः तादौ च नितिकृत्यतौ तवैचान्तश्च युगपत् अनिगन्तोञ्चतो वप्रत्यये न्यधी च ईषदन्यतरस्यां हिरण्यपरिमाणं धने प्रथमो चिरोपसम्पत्तौ कतरकतमौ कर्मधारये आर्यो ब्राह्मणकुमारयोः राजा च षष्ठी प्रत्ययनसि क्तेनित्यार्थे ग्रामशिल्पिनी राजा च प्रशंसायाम् आदिरुदात्तः सप्तमी हारिणौ धर्म्ये हरणे युक्ते च विभाषाध्यक्षे पापञ्च शिल्पिनी गोत्रान्ते वासिमाणव ब्राह्मणेषु क्षेपे अङ्गानि मैरय्ये भक्ताख्यास्तदर्थेषु गोबिडालसिंहसैन्धवेषूपमाने अके जीविकार्थे प्राचाङ्क्रीडायाम् अणिनियुक्ते शिल्पिनि चाक्रियः संज्ञायाञ्च गोतन्ति यवं पाले निनि उपमानं शब्दार्थप्रकृतावेव युक्तारोह्यादयश्च दीर्घकाशतुषभ्राष्ट्रवटञ्जे अन्त्यात् पूर्वं बहुवचः ग्रामे निवसन्तः घोषादिषु च छात्र्यादयः शालायां प्रस्थे वृद्धमकर्क्यादीनां मालादीनां च अमहन्नवं नगरेऽनुदीचाम् अर्मे चावरणं द्व्यच् न भूतादिकसञ्जीवमद्राश्मकज्जलम् अन्तः सर्वं गुणकार्त्स्न्ये संज्ञायां गिनिनिकाययोः कुमार्यां वयसि उदके केवले विगौ क्रतौ सभायां नपुंसके पुरे प्राचाम् अरिष्टगौडपूर्वे च न हास्तिन फलकमार्देयाः कुसूलकूपकुम्भशालम्बिले दिक्शब्दा ग्रामजनपदाख्या न चाराटेषु आचार्योपसर्जनश्चान्ते वासिनी उत्तरपदवृद्धौ सर्वं च बहुव्रीहौ विश्वं संज्ञायाम् उदराश्वेषु क्षेपे नदीबन्धुनि निष्ठोपसर्गपूर्वमन्यतरस्याम् उत्तरपदादिः कर्णो वर्णलक्षणात् संज्ञोपम्ययोश्च कण्ठपृष्ठग्रीवाजङ्घञ्च शृङ्गमवस्थायाञ्च नयोजरमरमित्रमृताः सोर्मनसि अलोमोषसि तत्त्वादयश्च आद्युदात्तं द्व्यच्छन्दसि वीरवीर्यौ च कूलतीरतूलमूलशालाक्षसमभव्ययी भावे कंसमन्तशूर्पपाय्यकाण्डं द्विगौ तत्पुरुषे शालायां नपुंसके कन्था च आदिश्चिह्नादीनां चेलखेटकटुकाण्डं गर्ह
सहायां चीरमुपमानं पललसूपशाकं मिष्टे कूलसूदस्थलकर्षाः संज्ञायाम् अकर्मधारये राज्यं वर्ग्यादयश्च पुत्रपुंभ्यः नाचार्यराजर्त्विक् संयुक्तजात्याख्येभ्यः चूर्णादिन्यप्राणिषष्ठ्याः षट्चकाण्डादीनि पुण्डं वनं प्रकृत्या भगालं श्रुतेर्नित्या बहुवच बहुव्रीहा बभसत् गतिकारकोपपदात्कृन् उभे वनस्पत्यादिषु युगपत् देवताद्वन्द्वे च नोत्तरपदेऽनुदात्तादाव पृथिवी रुद्रपूषमन्थिषु अन्तः थाथ घैक्ता च वित्रकाणां सूपमानाक्तः संज्ञायामनाचितादीनां प्रवृद्धादीनां च कारकादत्तश्रुतयोरेवाशिषे इत्थं भूतेन कृतमिति च अनोभावकर्मवचनः मनुतिन् व्याख्यानशयनासनस्थानयाजकादिक्रीताः सप्तम्याः पुण्यम् ऊनार्थकलहं तृतीयायाः इष्टं चानुपसर्गमसन्धौ नयो गुणप्रतिषेधे सम्पाद्यर्ह इतालमर्थास्तद्धिताः येतोश्च तदर्थे अचकावशक्तौ आक्रोशे च संज्ञायां कृत्योकेष्णुच्चार्वादयश्च विभाषा त्रिन्नन्न तीक्ष्णशुचिषु बहुव्रीहाविदमेत्तद्ध्या प्रथमपूरणयोः क्रियागणने संख्यायास्तनः विभाषाच्छन्दसि संज्ञायां मित्राजिनयोः व्यवायिनोऽन्तरं मुखं स्वाङ्गं नाव्ययदिक्शब्दगोमहत् स्थूलमुष्टिप्रतिवत्सेभ्यः निष्ठोपमानादन्यतरस्यां जातिकालसुखादिभ्यो नाच्छादनात्तो कृतमित प्रतिपन्नाः वा जाते नैषुभ्याम् अपि पूर्वं रस्वान्तेत्यात् पूर्वं बहोर्नैवदुत्तरपदभूम्नि न गुणादयो वयवाः उपसर्गात् स्वाङ्गं ध्रुवमपर्शो वनं समासे अन्तः अन्तश्च न निविभ्यां परेरभितो भाविमण्डलं प्रातस्वाङ्गं संज्ञायां निरुदकादीनि च अभिर्मुखम् अपाच्च स्फिगपूतविणाञ्जोध्वकुक्षसीरनाम नाम च अधेरुपरिस्थम् अनोरप्रधानकनीयसी पुरुषश्चान्वादिष्टः अतेरकृत्पदे नेरनिधाने प्रतिरंश्वादयस्तत्पुरुषे उपाद्यजनमगौरादयः सौरवक्षेपणे विभाषोत्पुच्छे द्वित्रिभ्यं पादन्मूर्धसु बहुव्रीहौ सक्तं चाक्रान्तात् परादिच्छन्दसि बहुलम् तृतीयः पादः अलुगुत्तरपदे पञ्चम्यास्तोकादिभ्यः ओजस्सहोम्भस्तमसस्तृतीयायाः मनसः संज्ञायाम् आज्ञायिनि च आत्मनश्च वैयाकरणाख्यायां चतुर्थ्याः परस्य च हलदन्तात् सप्तम्याः संज्ञायां कारणाम्नि च प्राचां हलादौ मध्यात् गुरौ अमूर्धमस्तकात् स्वाङ्गादगामे बन्धे च विभाषा तत्पुरुषे कृति बहुलं प्रावृच्छरत्कालदिवाञ्जे विभाषा वर्षक्षरशरवरात् धकालतनेषु कालनाम्नः श्रेवासवासिष्वकालात् यन्सिद्धपद्नातिषु च स्थे च भाषायां षष्ठ्या आक्रोशे पुत्रेण्यतरस्यां ऋतो विद्यायोनि सम्बन्धेभ्यः विभाषा स्वस्त्रिपत्योः आनङ्कृतो द्वन्द्वे देवताद्वन्द्वे च ईदग्नेः सोमवरुणयोः इद्वृद्धौ दिवोद्यावा दिवसश्च पृथिव्याम् उषासोषसः मातरा पितरा बुदीचां पितरा मातरा च छन्दसि स्त्रियाः पुंवद्भाषितपुंस्कादनुं समानाधिकरणे स्त्रियामपूरणि प्रियादिषु तस्लादिष्वा कृत्वसुचः यङ्मानिनोश्च न कोपधायाः संज्ञापूरण्योश्च वृद्धिनिमित्तस्य च तद्धितस्यारक्तविकारे स्वाङ्गाच्चेतः जातिश्च पुंवत्कर्मधारय जातीयदेशीयेषु घरूपकल्पचेलड्रुवगोत्रमततेषु न्योनेकाचो ह्रस्वः नद्याः शेषस्यान्यतरस्यां मुकितश्च आन्महतः समानाधिकरणजातीययोः व्यष्टनसङ्ख्यायाम बहुव्रीह्यशीत्योः त्रिस्त्रयः विभाषा चत्वारिंशत् प्रवृतो सर्वेषां हृदयस्य हृल्लेखयदण्डासेषु वा शोकश्यै रोगेषु पादस्य पदाज्यातिगोपहतेषु अद्यत्यतदर्थे हिमकाशिहतिषु च ऋचश्ये वा घोषमिष्टशब्देषु उदकस्योदस्संज्ञायां पेशं वासवाहनदिषु च एकहलादौ पूरयितव्यन्यतरस्यां मन्थोदनसक्तुबिन्दुवज्रभारहारविवदगाहेषु च इको ह्रस्वङ्ग्यो गालवस्य एकतद्धिते च ज्ञापोः संज्ञाछन्दसोर्बहुलं त्वे च इष्टकेशी कामालानां चिततूलभारिषु हित्यनव्ययस्य अरुद्विशदजन्तस्य मुम् इति काचों प्रत्यवच्च वाचं यमपुरन्द्रौ च कार्ये सत्यागतस्य श्येनतिलस्य पातेयी रात्रिः कृतिविभाषा नलोपोनयः तस्मान्नुडचि अभ्रान्नपानवेदान सत्यानमुचि नकुलनखनपुंसकनक्षत्रनक्रनाकेषु प्रकृत्या एकादिश्चैकस्य चादौ नगो प्राणेष्वन्यतरस्यां सहस्य सह संज्ञायां ग्रन्थान्ताधिके च द्वितीये चानुपाख्ये अव्ययी भावे चाकाले वोपसर्जनस्य प्रकृत्याशिषि समानस्य छन्दस्य मूर्धप्रभृत्युदर्केषु ज्योतिर्जनपदरात्रिनाभिनाम गोत्ररूपस्थानवर्णवयोवचनबन्धुषु चरणे ब्रह्मचारिणि तीर्थे ये विभाषोदरे दृग्दृशवतुषु इदं किमोरीष्की आसर्वनाम्नः विश्वग्देवयोश्च टेरद्यञ्चतोव प्रत्यये समः समे तिरसस्तिर्यलोपे सहस्य सद्रिः सदमादस्थयोश्छन्दसि द्यन्तरोपसर्गेभ्योपईत् ऊदनोर्देशे अषष्ट्य तृतीयास्थस्यान्यस्य दुगाशीरा शास्था स्थितोत्सुकोति कारकनागच्छेषु अर्थे विभाषा कुहक तत्पुरुषे चे रथवदयोश्च त्रिणे च जातौ तापत्यक्षयोः ईषदर्थे विभाषा पुरुषे कवञ्चोष्णे पथि च छन्दसि पृषोदरादीनि यथोपदिष्टं संख्या विसाय पूर्वस्या नस्या हनन्यतरस्याङ्गौ ढलोपे पूर्वस्य दीर्घोण
गुणः स हि बहुरोदवर्णस्य साढ्यै साढ्वा साढेति निगमे संहितायां करणे लक्षणस्याविष्टाष्टपञ्चमणिभिन्नच्छिन्नच्छिद्र स्रुवस्वस्तिकस्य न हि वृतिवृषिव्यधिरुचिसहितनिषुक्वौ वनगिर्योः संज्ञायां कोटरकिंशुलुकादीनां वले मतो बहुवचो नजिरादीनां श्रादीनां च इको वहे पीलोः उपसर्गस्य घै मनुष्ये बहुलम् इकः काशे तस्ते अष्टनः संज्ञायां छन्दसि च चितिः कवे विश्वस्य वसुराटोः नरे संज्ञायां मित्रे चर्षौ मन्त्रे सोमाश्वेन्द्रिय विश्वदेवस्य मतौ ओषधिश्च विभक्ताव प्रथमायां ऋचितुनुघ मक्षुतं पुत्रो ऋष्याणाम् इकस्मै यचोतस्तिङ्गः निपातस्य च अन्येषामपि दृश्यते चौ सम्प्रसारणस्य चतुर्थः पादः अङ्गस्य अलः नामी नतिस्रि चतस्रि छन्दस्युभयथा नृच नोपधायाः सर्वनामस्थाने च सम्बुद्धौ वाशपूर्वस्य निगमे शान्तमहतः संयोगस्य अप्त्रिन्द्रित् स्वस्त्रि नप्त्रि नेष्ट्रि त्वष्ट्रि क्षत्रि होत्रि पोत्रि प्रशास्त्रीणाम् इन्हन् पूषार्यं नांशौ सौ च अक्तसन्तस्य च धातोः अनुनासिकस्य क्विझलोः किङिति अज्जनगमां सनि तनोतिर्विभाषा क्रमश्चक्त्वे छ्वोः षूडनुनासिके च ज्वरत्वरश्रिव्य विमवामुपधायाश्च राल्लोपः असिद्धवदत्राभात् स्नान्नलोपः अनिदितां हलोपधायाः किङिति दंशसञ्जस्वञ्जां शपि रञ्जैश्च घञ्च भावकरणयोः स्यदो जवे अवोदयधौद्म पृष्ठथैमष्टधाः नैञ्चैः पूजायां त्विस्कन्दिस्यन्दोः जान्तनशां विभाषा भञ्जैश्च चिणि शासैदं हलोः शाहौ अन्तेर्जः अनुदात्तोपदेशवनतितनोत्यादीनामनुनासिकलोपोज्झलि किङिति वाल्यपि नक्तिचिदीर्घश्च गमः क्वौ विड्वनोरनुनासिकस्यात् जनसनखनां सञ्जलोः ये विभाषा तनोतिर्यकि सनक्तिचिलोपश्चास्यान्यतरस्याम् आर्धधातुके भ्रस्जोरोपधयोरमन्यतरस्याम् अतो लोपः यस्य अलः यस्य विभाषा णेरनिति निष्ठायां सेटि जनिता मन्त्रे शमिता यज्ञे अयामन्ताल्वायन् विष्णुषु यपि लघुपूर्वात् विभाषापः युप्लुवोर्दीर्घश्छन्दसि क्षयः निष्ठायामन्यदर्थे वाक्रोशदैन्ययोः स्यचिसीयुट्टासिषु भावकर्मणोरुपदेशे जनग्रहदृशां वा चिन्वदिच्च दीङ्गो युडचि किङिति आतो लोप इति च ईद्यति भूमास्थागापा जहातिसां हलि एर्लिङ्गि वान्यस्य संयोगादेः नल्यपि मयतेरिदन्यतरस्यां लुङ्लङ् ड्रिङ् ष्वडुदात्तः आडजादीनां छन्दस्यपि दृश्यते न माङ्ग्योगे बहुलं छन्दस्य माङ्ग्योगेऽपि इरयोरे अचिष्णुधातु भ्रुवां योरियङ्गुवङ्गौ अभ्यासस्यास्य वर्णे स्त्रियाः वांशसोः इणो यण् एरनिकाचो संयोगपूर्वस्य ओः सुबे वर्षाभ्वश्च न भूसुधियोः छन्दस्युभयथा विष्णुवोः सार्वधातुके भुवो बुग्लुङ् डिटोः ऊदुपदाया गोहः दोषोणौ वाचित्तविरागे हितां ह्रस्वः चण्डमुलो दीर्घोऽन्यतरस्यां खचिः ह्रस्वः ह्लादो निष्ठायां छादीर्घेद्व्युपसर्गस्य स्मन्त्रन् क्विषु च गमः न जनखनघसां लोपः किङित्यनगे तनिपत्योश्छन्दसि घसिपसोर्हलि च ऊझल्भ्यो हेर्धिः श्रोष्ट्रेणो प्री क्रि वृभ्यश्छन्दसि अङ्गितश्च चिणोलोप अतो हेः उतश्च प्रत्ययाद संयोगपूर्वात् लोपश्चास्यान्यतरस्यां वोः नित्यं करोतेः ये च अत उत्सार्वधातुके श्नसोरल्लोपः श्नाभ्यस्तयोरातः ईहल्यघोः इद्दरिद्रस्य भ्योऽन्यतरस्यां जहातिश्च आचहौ लोपो ये वसुरेद्धावभ्यासलोपश्च अत एकल् मध्ये नादेशादिर्लिटि थलि च सेटि त्रिफलभजद्रपश्च राधो हिंसायां वाज्री भ्रमुत्रसां फणाञ्च सप्तानां न शसददवादिगुणानाम् अर्वणस्रसावनयः मघवा बहुलं भस्य पादः पत् वसोः सम्प्रसारणं वाह ऊट् श्वयोमघोनाम तद्धिते अल्लोपो नः शपूर्वहन् धृतराज्यामणि विभाषाङ्गिष्योः न संयोगाद्वमन्तात् अचः उद ईत् आतो धातोः मन्त्रेष्वाङ्ग्यादिरात्मनः तिविंशतिर्डिति एः नस्तद्धिते अन्नष्टखोरेव ओर्गुणः हेलोपो कत्वाः यस्येति च सूर्यतिष्यागस्त्य मत्स्यानां य उपधायाः लस्तद्धितस्य आपत्यस्य च दद्धिते नाति क्यच्व्यश्च बिल्वकादिभ्यश्चस्य लोक त्रिष्ठिमे यस्सु एः स्थूलदूरयुवह्रस्वक्षिप्रक्षुद्राणां यनादिपरं पूर्वस्य च गुणः प्रियस्थिरस्फिरोरु बहुलगुरुवृद्धतृप्तदीर्घवृन्दारकाणां प्रस्थस्प वर्बंहि गर्वर्षि तृप्द्राघिवृन्दाः बहुर्लोपो भूच बहोः इष्टस्य यट् च ज्यादादीयसः ररितो हलादिर्लघोः विभाषर्जुश्छन्दसि प्रकृत्यैकाच् इणन्यनपत्ये गाथि विदधि केशिगणिपणिनश्च संयोगादिश्च अन् ये च भावकर्मणोः आत्मध्वानोके नम पूर्वोपत्ये वर्मणः ब्राह्मो जातौ कर्मस्ताच्छील्ये औक्षमनपत्ये दाण्डिनायन हस्तिनायनाथर्वणिक जह्माशिनेय वाशिनायनि रौणहत्य धैवत्य सारवैक्ष्वाक मैत्रेय हिरण्मयानि ऋत्य वास्त्य वास्त्वमाध्वी हिरण्ययानि छन्दसि इति षष्ठोऽध्यायः।